वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति महामहोपाध्याय नागेशोपाध्याय प्रणीत वैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य प्रवृत्तं यत् पञ्चदशं पत्रं सुबर्थविचारसम्बद्धं तत्र कर्तृकर्मणोः कृती इति सूत्रार्थविचारः इत्येनम् अंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, सूत्रे कृति इति पदस्य अनावश्यकत्वम् इति विचारः, नलोकाव्ययनिष्ठा खलर्थतृणाम् इति सूत्रे अनुवृत्त्यर्थं कृद्ग्रहणम् इति यदुक्तं तन्निराकरणम्, एवम् उभयप्राप्तो कर्मणि इति सूत्रे अनुवृत्त्यर्थं कृद्ग्रहणमावश्यकम् इति यदुक्तं तन्निराकरणम्, कर्तृसामान्यग्रहणाय कृद्ग्रहणम् आवश्यकम् इति यदुक्तं तस्यापि निराकरणम्, अन्ते पाठस्य सारः इत्येते मुख्याः अंशाः भवन्ति अद्यतने पाठे। अतीते पाठे विशेषणादेव राजशब्दाद् षष्ठीविभक्तिः प्रवर्तते, न तु विशेष्यवाचकात् पुरुषादिपदात् इति विस्तरेण निरूपितम्। तत्र प्रसङ्गात् सम्बन्धत्वेनैव सम्बन्धो गम्यते न तु विशिष्या इति गदाधराचार्याणां सिद्धान्ते हस्तस्य चैत्रः एवं दण्डीपुरुषस्य इत्येवं रीत्या प्रयोगः स्यात् इति तत्र शङ्कायां कृतायां सत्यं शास्त्ररीत्या तेषां सम्भवो अस्ति, किन्तु प्रयोगाभावात् ते न प्रयुज्यन्ते इति गदाधराचार्याणां मतं। तन्मतम् अस्मद्गुरुचरणैः उक्तया रीत्या निराकृतं। ततः सम्बन्धस्य द्विष्ठत्वे यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इति सूत्रभाष्यप्रामाण्यम्, एवं वृद्धानामपि तत्र सम्मतिः अस्ति इति निरूपणं। मम भ्राता इत्यादौ काल्पनिकः अवयवावयुभावः षष्ठ्यर्थः इति विचारः। ततः षष्ठीहेतुप्रयोगे इति सूत्रस्य लघुव्याख्यानं मञ्जूषारीत्या तत्सूत्रार्थविचारः, अन्ते पाठस्य सारः इत्येते अंशाः अतीते पाठे प्रस्तुताः। सम्प्रति अस्मिन् पाठे कर्तृकर्मणोः कृती इति सूत्रस्य लघुव्याख्यानं, कृद्ग्रहणम् अनावश्यकमेव इति पूर्वपक्षिणः आक्षेपः, तदनन्तरं भोः नलोकाव्ययनिष्ठा खलर्थतृणामिति सूत्रे अनुवृत्त्यर्थम् अत्र कृद्ग्रहणं कृतम्, एवञ्च उत्तरार्थं कृद्ग्रहणम् आवश्यकम् इति शङ्का, तस्याः शङ्कायाः निराकरणं। पुनः शङ्का कृता उभयप्राप्तौ कर्मणि इत्यत्र उभयप्राप्तौ इति पदे बहुव्रीः सिद्ध्यर्थं नाम अन्यपदार्थबोधनार्थम् इतः कृति इति पदं तत्र अनुवर्तते चेत् अन्यपदार्थबोधो भवति, अतः तदर्थं कृतिग्रहणम् आवश्यकम् इति चेत् तदपि निराकृतं। भवतु तर्हि कृत् नाम प्रत्ययः इति नार्थः, करोति इति कृत् इति व्युत्पत्त्या कर्तृसामान्यस्य अत्र ग्रहणार्थं कृत् इति पदम् आवश्यकम् इत्युक्ते कृत् इति पदं विना अपि कर्तृसामान्यस्य ग्रहणं भवत्येव। अनया रीत्या
याः याः शङ्काः कृताः तासां सर्वासां शङ्कानां समाधानपुरस्सरम् अस्मिन् सूत्रे कुरुद्ग्रहणं व्यर्थमेव इति पूर्वपक्षिणः आशयः। ततः पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे विचार्यन्ते। कर्तृकर्मणोः कृति इति सूत्रस्य आदौ किञ्चिदिव लघुव्याख्यानं क्रियते। अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीयस्मिन् पादे पञ्चषष्टितममिदं सूत्रं कर्तृकर्मणोः कृति इति। कर्तृकर्मणोः कृति इति पदविभागः द्विपदं सूत्रमिदं। कर्ता च कर्म च कर्तृकर्मणि तयोः कर्तृकर्मणोः इति द्वन्द्वसमासः। अत्र षष्ठी शेषे इति सूत्रेण षष्ठी इति पदम् अनुवर्तते। तेन कुरुति इत्युक्ते कुर्त् इति प्रत्ययः इति हेतोः प्रत्ययग्रहणे तदन्तग्रहणं तथा च कुर्दन्तेन योगे सति कर्तरि कर्मणि च षष्ठी स्यात् इति सूत्रार्थः। उदाहरणं कृष्णस्य कृतिः। अत्र कृतिः नाम क्रिया इत्यर्थः। नाम कृष्णकर्तृका क्रिया इत्यस्मिन् अर्थे अत्र कर्तरि षष्ठी विभक्तिः भवति। तेन कृष्णस्य इति भवति। एवं जगतः कर्ता कृष्णः इत्यत्र जगत्कर्मकसृष्टिकर्ता कृष्णः इत्यत्र जगत् शब्दात् प्रकृतसूत्रेण कर्मणि षष्ठी विभक्तिर्भवति। तेन जगतः कर्ता कृष्णः इति। कुर्त् नाम किम् इत्युक्ते कुर्दतिं सन्निहिते धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृत्संज्ञः स्यात् इति। तथा च नुल् तृचौ इति सूत्रादारभ्य ये ये प्रत्ययाः सन्ति ते सर्वेपि कुर्त् प्रत्ययाः। नुल्लु तृचु अच् इत्येवमाद्यः प्रत्ययः। अत्र सूत्रे कर्तृकर्मणोः इति विशेषणेन शस्त्रेण भेत्ता इत्यत्र करणे तृतीया भक्तिर्न भवति। यद्यपि भेत्ता इति कृदन्तं नाम भिदर्विदारणे इत्यस्मात् धातोः नुल् तृजुसूत्रेण तृच् प्रत्यये कृते तृजन्तमिदम् अर्थात् कृदन्तं। कृदन्तेन योगः अस्ति इति हेतोः शस्त्रशब्दात् करणे षष्ठी स्यात्। तद्वारणे कर्तृकर्मणोः इत्युक्तं। शस्त्रं तु न कर्ता न कर्म किन्तु करणम् इति हेतोः अस्य सूत्रस्य अत्र अप्रवृत्य करणे तृतीया एव सिद्ध्यति। अस्मिन् सूत्रे कृति इति पदं मास्तु। कर्तृकर्मणोः इत्येव सूत्रं पठ्यताम्। कथम् इत्युक्ते सूत्रमस्ति केवलं कर्तृकर्मणोः इति। कर्ता नाम कारकं, कर्म इत्युक्तेपि कारकं। किं नाम कारकम् इत्युक्ते क्रियाजनकं कारकं, क्रियानिर्वर्तकं कारकम् इत्युक्तम्। अतः यत्र कुत्रापि किञ्चित् कारकम् अस्ति इत्युक्ते तत्र अवश्यं क्रिया भवेदेव। एतावत् अस्मिन् सूत्रे कर्तृकर्मणोः इति पदेन क्रिया आक्षिप्यते, क्रिया सन्निधाप्यते। कुतः? क्रियां विना कारकत्वमेव न सम्भवति। भवतु क्रियावाचकः कः भवति इत्युक्ते धातुरेव। अतएव भूवादयो धातवः इति सूत्रम्। क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः। एतावता किं जातं? सूत्रं कर्तृकर्मणोः इत्येव भवतु। कर्ता कर्म च द्वे कारके। कारकम् इत्युक्ते अवश्यं क्रियायाः तत्र आक्षेपः भवति, क्रियायाः सान्निध्यं भवति। क्रियावाचकः भवति धातुः, भुवादयो धातुसूत्रानुसारेण। धातोः द्विविधाः प्रत्ययाः उत्पद्यन्ते। नाम स्थूलतः इदानीं विचारः क्रियते। द्विविधाः प्रत्ययाः उत्पद्यन्ते। तिङ् प्रत्ययाः, कुर्त् प्रत्ययाः इति। तत्र तिङ् प्रत्ययाः साक्षात् धातोः न विधीयन्ते। यः कोऽपि धातुः भवतु तस्मात् धातुः तिङ् साक्षात् कुत्रापि न विधीयते।
कथं तर्हि वर्तमाने लिड् परोक्षे लिट् इत्यादिभिः सूत्रैः ये 10 लकाराः विहिताः तेषां स्थाने तिप्दस्झि इत्यादिना सूत्रेण 18 तिङः आदेशाः भवन्ति इति हेतोः तिङः सर्वदापि लादेशाः। यदा लादेशाः भवन्ति कर्तृकर्मणोः कृते इति सूत्रात् परं सूत्रं वर्तते न लोकाव्ये निष्ठा कदर्थतृणाम् इति। तत्र ल इति वर्तते। ल इत्युक्ते लकारस्य स्थाने ये आदेशाः भवन्ति तिङादयः तद्योगे तिङन्तेन योगे तु नो शत्रुशानजो वा तत्र तु षष्ठी विभक्तिः न प्रवर्तते इत्युक्तम्। परिशेषात् किं जातम् इत्युक्ते नाम धातोः द्विविधाः प्रत्ययाः उत्पद्यन्ते तिङ्प्रत्ययाः कृत्प्रत्ययाश्च। तिङ्प्रत्ययानां विषये इदं सूत्रं न प्रवर्तते। कुतः नलोगावि इत्यादिना सूत्रेण तिङां लादेशत्वेन षष्ठी निषेधात्। परिशेषात् किं जातम् इत्युक्ते कुर्दन्तेन योगे एव इयं षष्ठी विभक्तिः प्रवर्तते इति हेतोः अस्मिन् सूत्रे कृति इति पदम् अनावश्यकमेव इति आक्षेपः। अत्र शङ्का भवति, भोः कृद्ग्रहणस्य अनावश्यकत्वम् इति भवता वक्तुं न शक्यते, तत् आवश्यकमेव। कथम् इत्युक्ते प्रकृतसूत्रेण प्राप्ता या षष्ठी तस्याः षष्ठ्याः निषेधः न लोकाव्ये निष्ठा कदर्थतृणाम् इति सूत्रेण उक्तः। सम्यक् श्रूयता। तत्र अव्ययांशोऽपि अस्ति। ल उ उक अव्यय। तच्च अव्ययं कीदृशं भवेत् इत्युक्ते कृदव्ययमेव भवेत् इत्येतदर्थं नाम नलोकाव्यय इत्यादि सूत्रे अव्ययपदे योजनार्थं प्रकृतसूत्रे कृद्ग्रहणम् आवश्यकं। तेन सः निषेधः कुत्र भवति इत्युक्ते कृदन्तम् अव्ययं यद्भवति तत्रैव निषेधः प्रवर्तते इत्येतादृशप्रयोजनसिद्ध्यर्थम् अस्मिन् सूत्रे कृद्ग्रहणम् आवश्यकमेव इति। अत्र प्रसङ्गात् नलोकाव्ये निष्ठा कदर्थतृणाम् इति सूत्रस्य अर्थः तदुदाहरणानि च प्रदर्श्यन्ते। अत्र ल उ उक अव्यय निष्ठा खदर्थ तृन् इत्येतेषाम् अंशानां योगः यत्र अस्ति तत्र षष्ठी विभक्तिः न प्रवर्तते इति तत्सूत्रार्थः न लोकावनिष्ठा कर्तृतॄणाम् इत्यस्य। सम्प्रति लादेशस्य उ उक अव्यय निष्ठा कदर्थतृन् इत्येतेषां क्रमेण उदाहरणानि दीयन्ते। सम्प्रति का आवश्यकता इत्युक्ते अग्रे स्वयमेव भवद्भिर्ज्ञायते। इदानीं लादेशस्य उदाहरणं कुर्वन् कुर्वाणो वा सृष्टिं हरिः इति। अत्र डुकुरी करणे इति धातुः। तस्मात् धातोः वर्तमाने लट् इति सूत्रेण लट् लकारः क्रियते। तस्य स्थाने लटः शत्रुशान च वप्रथमा समानाधिकरणे इति सूत्रेण शत्रु एवं शानच् इति द्वौ आदेशौ प्रवर्तेते। सम्प्रति डुक्रीकरणे इति धातुः उभयपदी इति हेतोः लकारस्य स्थाने शत्रु आदेशोऽपि भवति शानचादेशो भवति। शत्रादेशे कृते कुर्वन् इति शत्रन्तमिदम् एवं कुर्वाणः इति शानजन्तमिदम्। इदानीं प्रयोगं पश्यामः। कुर्वन् कुर्वाणो वा सृष्टिं हरिः इति। कुर्वन् इति शब्दः कृदन्तः, कुर्वाणः इति शब्दः कृदन्तः। तेन कृदन्तेन योगे
सृष्टि इति शब्दात् प्रकृतसूत्रेण कर्मणि षष्ठ्या भाव्यं कर्तृकर्मणोः कृति कुर्वन् कुर्वाणः इति द्वावपि कुर्दन्तौ तद्योगे सृष्टि इति शब्दात् कर्मणि षष्ठी विभक्तिः प्राप्ता किन्तु लादेशत्वात् नाम शत्रु इति शत्रन्तम् एवं शानजन्तम् इत्युक्ते शत्रुशानचौ लादेशविधिहेतोः तद्योगे षष्ठी विभक्तिः तत्र न प्रवर्तते तेन सृष्टिम् इति कर्मणि द्वितीया एव भवति इति लादेशस्य उदाहरणं। द्वितीयः अंशः उ उ नाम सनाशंस भिक्ष उः इति सूत्रम्। सन्नन्तात् आशंस इत्यस्मात् भिक्ष इत्यस्मात् च धातुः उ इति प्रत्ययः भवति। यथा हरिन् दिदृक्षुः दिदृक्षा इति सन्नन्तं तस्मात् उ प्रत्ययः। इदानीम् अत्र दिदृक्षुः इति कृदन्तमस्ति इति हेतोः हरिशब्दात् कर्मणि षष्ठी विभक्तिः प्राप्ता किन्तु उ प्रत्ययान्तेन योगे षष्ठी न भवति इत्युक्तत्वात् कर्मणि द्वितीया भवति हरिन् दिदृक्षुः। उक दैत्यान् घातुको हरिः इत्युदाहरणम्। अत्र घातुकः इत्यत्र हन् हिंसायाम् इत्यस्मात् धातोः लश पत पद स्था भू वृष हन कम गम श्रूभ्य उकय इति सूत्रेण उकै प्रत्ययः क्रियते। हन् उकै नाम यकारसर्वसम्बन्धलोपे हन् उक हकारस्य स्थाने घकारादेशः घन् उक अतुबुधायसूत्रेण उदावृत्तिः ततः हनस्तोचनसूत्रेण नकारस्य स्थाने तकारादेशस्य कृते घात् उक घातुक सुप्रत्ययविसर्गे च घातुकः इति। अयं घातुक इति शब्दः कृदन्तः अस्ति अतः कृदन्तेन योगे दैत्यशब्दात् प्रकृतसूत्रेण इत्युक्ते कर्तृकर्णसूत्रेण षष्ठ्या भाव्यं दैत्यानाम् इति किन्तु अत्र उकप्रत्ययान्तेन योगे षष्ठी निषिद्धा अतः कर्मणि द्वितीया एव भवति। अव्ययं जगत् सृष्ट्वा अत्र सृष्ट्वा इति कृदन्तमेव अतः यथा जगतः कर्ता इत्यत्र जगत् शब्दात् कर्मणि षष्ठी तद्रीत्या अत्रापि जगत् शब्दः षष्ठ्या भाव्यं किन्तु अव्ययेन योगे षष्ठी न भवति इत्युक्तत्वात् अत्र सृष्ट्वा इति अव्ययं वर्तते तेन अत्र जगत् शब्दात् षष्ठी न किन्तु कर्मणि द्वितीया। क्त्वा तोसुन् कसुनः इति सूत्रम्। क्त्वा प्रत्ययान्तं तोसुन् प्रत्ययान्तं कसुन् प्रत्ययाञ्च अव्ययं भवति इति। सम्प्रति सृष्ट्वा इति क्त्वा प्रत्ययान्तम् अव्ययम् अतः अव्ययेन योगः अस्ति इति हेतोः अत्र कर्मणि या षष्ठी प्राप्ता तन्निषेधे द्वितीया भक्तिरेव भवति। अनन्तरं निष्ठा यथा विष्णुना हताः दैत्याः दैत्यान् हतवान् विष्णुः अत्र निष्ठा नाम किम् इत्युक्ते क्तक्तवतु निष्ठा इति सूत्रम्। क्त प्रत्ययस्य क्तवतु प्रत्ययस्य च निष्ठा इति। वस्तुतः निष्ठा इति सूत्रं यद्भवति तत्तु क्तप्रत्ययविधायकं सूत्रं क्तवतु प्रत्ययविधायकं सूत्रं भवतु। सम्प्रति विष्णुना हताः दैत्याः इत्यत्र हनधातोः क्तप्रत्ययः कृतः हता इति निष्ठान्तेन योगः अस्ति। यद्यपि अयं कृदन्तः किन्तु निष्ठान्तः अयमस्ति इति हेतोः तत्र कर्तरि प्राप्ता षष्ठी निषिद्धा तेन तृतीया एव भवति विष्णुना हताः दैत्याः। एवं दैत्यान् हतवान् विष्णुः इत्यत्र हनधातोः क्तवतु प्रत्यये कृते हतवान् इति शब्दः कृदन्तः अस्ति इति हेतोः कर्मणि षष्ठी प्राप्ता दैत्यशब्दात् किन्तु निष्ठान्तेन योगः अस्ति इति हेतोः षष्ठ्याः निषेधे द्वितीया विभक्तौ दैत्यान् हतवान् विष्णुः इति भवति। अनन्तरं खलर्थे ईषत्करः प्रपञ्चो हरिणा इत्युदाहरणम्। अत्र ईषत् इति उपपदपूर्वकात् डुकरीकरणि इत्यस्मात् धातोः
ईषद्दुस्सुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रेण खल् प्रत्ययः भवति। लकारस्य अनुबन्धलोपः, ककारस्य अनुबन्धलोपः, अकार मात्रं तिष्ठति। सार्वधातुकार्धसूत्रेण ऋकारस्य नाम कृ इत्यत्र ऋकारस्य गुणे रपरत्वे च करः। अत्र ईषत्करः इति यः शब्दः अयञ्च कृदन्तः अस्ति। कृदन्तेन योगे पूर्वोक्तया रीत्या हरिणा इत्यत्र कर्तरि षष्ठ्यां हरेः इति स्यात्, किन्तु खलर्थयोगे षष्ठ्याः निषेधात् अत्र कर्तरि षष्ठी न किन्तु तृतीयैव। अन्तिमः अंशः तृन् इति। तृन् नाम प्रत्याहारः। कथम् इत्युक्ते लटः शतृशानचावप्रथमा समानाधिकरणे इति सूत्रे शत्रु इत्यत्र यत् तृ इति वर्तते, केवलं तृ तावदेव ग्राह्यं, ततः आरभ्य तृन् इति अग्रे सूत्रं, तद्घटकः यः नकारः तावत्पर्यन्तम् अयं तृन् इति प्रत्याहारः। इदानीम् अत्र तृन् इति प्रत्याहारे क्रमेण उदाहरणानि दीयन्ते। सोमं पवमानः इति। पूयि पवने इति धातुः, तस्मात् धातोः पूङ् यजोः शानन् इति सूत्रेण शानन् प्रत्ययः भवति। अयं शानन् प्रत्ययः तृन् प्रत्याहारे अस्ति। भवतु शानन् इत्यत्र शकार नकरणमन्दलोपे आन मात्रं तिष्ठति। पू आन कर्तरि शप् गुणे अवादेशे पव आन आने मुगागमे कृते पवमान सुप्रत्ययसर्गे च पवमानः। इदानीं पवमान इति शब्दः कृदन्तः अस्ति इति हेतोः तद्योगे सोमशब्दात् कर्मणि षष्ठी विभक्तिः प्राप्ता, किन्तु तृन् प्रत्याहारः। अतः तृणायोगे एवं वक्तव्यं, तृण् प्रत्ययन इति न वक्तव्यं, तृन् प्रत्याहारघटक शानन् प्रत्ययान्तेन योगे अत्र षष्ठी निषिद्धा कर्मणि द्वितीया। एवं चानश् इति प्रत्ययः सोऽपि तृन् प्रत्याहारघटकः, यथा आत्मानं मण्डयमानः इति प्रयोगः। अत्र मणिभूषायाम् इत्यस्मात् धातोः ताच्छील्यवयो वचनशक्तिषु चानश् इति सूत्रेण चानश् प्रत्ययः आन मात्रं तिष्ठति। माड् आन इदितयं धातुः, तेन इदितोनुं धातोः नुमागमः नत्वं मण्डि आन, अनन्तरं मण्डे आन, अयादेशे मण्डय आन। इदानीं मुगागमे कृते मण्डयमान कर्तरिषपि मण्डयमानः। इदानीं मण्डयमानः इति शब्दः कृदन्तः अस्ति इति हेतोः आत्मनिशब्दात् कर्मणि षष्ठी प्राप्ता, किन्तु तन्निषेधे नाम तृन् प्रत्याहारघटकत्वात् तन्निषेधे कर्मणि द्वितीयैव। एवं वेदमधीयन् इति। अत्र वेदम् अधीयन्, अधि इत्युपसर्गपूर्वकात् इङ् अध्ययन् इत्यस्मात् धातोः इङ्धार्योः शत्रकुरुच्छ्रिणि इति सूत्रेण शत्रुप्रत्ययः भवति। नाम इङ् तथा धारि इत्यस्मात् नाम एताभ्यां द्वाभ्यां धातुभ्यां शत्रु इति प्रत्ययः भवति अकुरुच्छ्रिणि। इदमत्र न विस्मर्तव्यम्, अयं शत्रु इति तु स्वतन्त्रः प्रत्ययः, न तु लटश्चतुर्शानचावित्यादि सूत्रेण लटः स्थाने विहितः शत्रु इति नास्त्ययं स्वतन्त्रः। इदानीम् अधीयन् अनया रीत्या शत्रुप्रत्यये कृते अधीयन् इति रूपं सिद्ध्यति। अत्र अधीयन् इति कृदन्तः अस्ति इति हेतोः वेदशब्दात् षष्ठी प्राप्ता, किन्तु पूर्वमुक्तं किल तृन् प्रत्याहारे शत्रुप्रत्ययोऽप्यस्ति तदन्तत्वात् नाम शत्रुप्रत्ययान्त शब्दयोगे तु न इत्युक्तत्वात् कर्मणि द्वितीया एव। अनन्तरं तृन् इति इदानीं प्रत्ययः, नाम तृन् प्रत्याहारे अयं तृन् प्रत्ययः कर्ता लोकान्। इदानीं डुक्रीकरण इत्यस्मात् धातु तृन् इति सूत्रेण तृन् प्रत्ययः, तत्र कुरुतृ तत्र सार्धसूत्रेण गुणे रपरत्वे च कर्तृ शब्दप्रक्रमे कर्ता, कर्ता इति शब्दः कृदन्तः अस्ति। अतः लोकानां कर्ता इत्येवं रीत्या षष्ठी विभक्तिः प्राप्ता लोकशब्दात्, किन्तु तृन् प्रत्ययान्तयोगः अत्र अस्ति इति हेतुः तृन् प्रत्याहारघटक तृन् प्रत्ययान्त शब्दयोगः कर्ता इत्यस्य योगः अस्ति इति हेतोः
अत्र कर्मणि षष्ठी न किन्तु द्वितीयैव इति वस्तुतः नलोकाव्यसूत्रस्य उदाहरणं। सम्प्रति किमर्थम् एतावता दीर्घतया सर्वेषाम् उदाहरणं प्रदर्शनं जातम् इत्युक्ते अस्मिन् सूत्रे अव्ययांशः अस्ति। पूर्वस्माभिः उदाहरणं दत्तं जगत् सृष्ट्वा इति, तच्च अव्ययं कृदन्ताव्ययमेव स्यात्। यथा जगत् सृष्ट्वा इति तु पूर्वमुक्तरीत्या सृजविसर्गे इत्यस्मात् धातोः त्वाप्रत्यये कृते सृष्ट्वा इति कृदन्तमव्ययम् इति हेतोः तत्रैव अयं निषेधः भवति। उच्चैः कटानां सृष्ट इत्यत्र उच्चैः इति अव्ययं, किन्तु कृदन्तमव्ययं नास्ति, तत्र अयं निषेधो नास्ति। निषेधस्य अभावे कटानाम् इति तत्र षष्ठी विभक्तिः भवत्येव इति। अतः एतावत् कः सारः इत्युक्ते नलोकाव्ये निष्ठागरतृणामिति सूत्रे अव्ययपदेन कृदव्ययस्य ग्रहणार्थम् अस्मात् सूत्रात् तत्र कृद्ग्रहणस्य अनुवृत्त्यर्थं कृद्ग्रहणम् आवश्यकमेव किल इति प्रश्नः। तत्र समाधानमुच्यते, भोः कर्तृकर्मणोः तावदेव सूत्रं पठ्यताम्, अथापि नाम कृद्ग्रहणस्य अभावेपि अव्ययं नाम कृदव्ययम् इत्येव गृह्यते। कथमित्युक्ते अत्र सूत्रे कर्तृकर्मणोः तावदेव अस्ति, अव्ययमिति पदं वर्तते, इदं तत्र न वर्तते। तथा च अव्ययार्थस्य ये कर्तृकर्मणि तत्र षष्ठी निषेधः भवति। अव्ययार्थस्य ये कर्तृकर्मणि इत्युक्ते पूर्वमुक्तं कर्ता कर्म इत्युक्ते क्रियासम्बन्धे सत्येव भवति इति हेतोः कृदव्यये एव भवति। तत्रैव धातुपातक्रियायाः विधानमिति हेतोः तत्रैव कर्तृकर्मणि। अतः जगत् सृष्ट्वा इत्यादौ कृदव्यययोगे एव निषेधः भवति। उच्चैः कटानां सृष्ट इत्यत्र तु उच्चैः इति कृद नाम कर्तृकर्मसम्बन्धः तत्र नास्ति इति हेतोः तत्र षष्ठीविभक्तिनिषेधः नास्ति इति वक्तुं शक्यते। अतः नलोकाव्ये इति सूत्रे अनुवृत्त्यर्थं कृद्ग्रहणम् आवश्यकम् इति निरस्तं भवतु। अग्रे उभयप्राप्तौ कर्मणि इति सूत्रं वर्तते, तत्र अनुवृत्त्यर्थं कृद्ग्रहणम् आवश्यकम् इति। अत्र उभयप्राप्तौ इत्यत्र उभयोः प्राप्तिः यस्मिन् इति बहुव्रीहि समासः आश्रयते। अत्र यस्मिन् इत्युक्ते अन्यपदार्थः कः इत्युक्ते अस्मात् सूत्रात् कृति इति पदम् अनुवर्तते चेत् यस्मिन् कृति नाम कोऽर्थः, यत्र एकेन कृदन्तेन योगः वर्तते तत्र अयं नियमः प्रवर्तते। उभयप्राप्तौ कर्मणि उभयोः प्राप्तिः यस्मिन् कृति तत्र कर्मण्येव षष्ठी न तु कर्तरि इति। तेन किं भवति, आश्चर्यो गवां दोः अगोपेन इति वर्तते। दोहः इति कृदन्तं, दोः प्रपूर्णे इत्यस्मात् धातोः अच् प्रत्यये घञ् प्रत्यये वा। एतावता अत्र वाक्यं पश्यन्तु, आश्चर्यः गवां दोहः अगोपेन इत्युक्ते एकेन कृदन्तेन योगः अस्ति इति हेतोः उभयप्राप्तौ कर्मणि इति नियमानुसारेण गोशब्दात् एव कर्मणि षष्ठी भवति, न तु अगोपशब्दात् कर्तरि षष्ठी विभक्तिर्न भवति। अत एव अगोपशब्दात् कर्तरि तृतीयायाम् अगोपेन इति भवति इति प्रयोजनम्। इदानीम् अस्मिन् सूत्रे नाम उभयप्राप्तकर्मणि सूत्रे कृति इति पदस्य अनुवृत्तिः स्वीक्रियते। तेन एककृदन्तयोगे एव अयं नियमः पूर्वं यथा उक्तम्, आश्चर्यो गवां दोः अगोपेन। एवं स्थिते ओदनस्य पाकः ब्राह्मणानां प्रादुर्भावः इति वाक्यम्। अत्र नाम कृदन्तद्वययोगः अस्ति। कथं, पाकः इत्येकः कृदन्तः शब्दः, प्रादुर्भावः इति अपरः कृदन्तः शब्दः। एतावत् कृदन्तद्वययोगे तु अयं नियमः न प्रवर्तनीयः। अत एव तत्र ओदनस्य पाकः इति कर्मणि षष्ठी भवति, ब्राह्मणानां प्रादुर्भावः कर्तरि अपि षष्ठी न उभयप्राप्तौ कर्मण्येव नियमः नास्ति। सः नियमः कुत्र भवति इत्युक्ते एककृदन्तेन योगे एव। अत्र तु कृदन्तद्वययोगः अस्ति इति हेतोः नियमः न प्रवर्तते। इदानीं यदि कृति इति पदं नास्ति, उभयोः प्राप्तिः उभयप्राप्तिः इति षष्ठी तत्पुरुषसमासः स्वीक्रियते चेत् भिन्नक्रियाकर्तृकर्मणोः अयं नियमो न स्यात्।
न ओदनस्य पाकः ब्राह्मणान् प्रवर्तते इत्यत्र नियमस्य अभावे उभयत्रापि अत्रापि अयं नियमः प्रवर्तेत। कृति इत्यनुवृत्तौ तु बहुव्रीहिसमासः स्वीक्रियते पूर्वमुक्तं, नाम उभयोः प्राप्ति यस्मिन् कृति। अतः एककृदन्तयोगे एव नियमः, यत्र कृदन्तद्वययोगः तत्र नियमः नास्ति। नियमाभावे कर्मणि अपि षष्ठीविभक्तिः भवति, कर्तरि षष्ठीविभक्तिर्भवति। एतदर्थं नाम एतादृशार्थस्य बोधनार्थं सूत्रे अत्र कृद्ग्रहणम् आवश्यकं किल इति प्रश्नः। समाधानमुच्यते तत्रापि अनावश्यकमेव। भवता किमुच्यते, अन्यपदार्थवाचकपदस्य कृति इत्यस्य आवश्यकता उत्तरसूत्रे अस्ति, किन्तु अन्यपदार्थवाचकपदस्य अभावे एव बहुव्रीहिः अस्ति। यथा एकाचो द्वे प्रथमस्य इति, अत्र एकः अचु यस्मिन् इति बहुव्रीहि, अन्यपदार्थः तत्र कोऽपि न निर्दिष्टः, अथापि बहुव्रीहिसमासः स्वीकृतः एव। प्रकृतेपि ओदनस्य पाकः ब्राह्मणानां प्रादुर्भावः इत्यत्र भाष्यप्रयोगः अस्ति इति हेतोः अत्र यथा एकाचो द्वे प्रथमस्य इत्यत्र अन्यपदार्थवाचकपदस्य अभावेपि बहुव्रीहिः, उभयप्राप्तौ इति पदेपि उभयोः प्राप्तिः यस्मिन् तावदेव तत्र उच्यते इति हेतोः अत्र बहुव्रीहि बोधनार्थम् इतः कृति इति पदस्य अनुवृत्तिः आवश्यकी इति तु नास्ति। तस्मात् बहुव्रीहिः सिद्ध्यत्येव, तदर्थमपि उभयप्राप्तो क्रमे सूत्रे अनुवृत्त्यर्थमपि कृति इति पदम् अनावश्यकमेव इति निराकृतं। तर्हि अन्यत् प्रयोजनं शङ्क्यते कृति इत्यस्य। कथम् इत्युक्ते, कर्तृकर्मणोः कृति इत्युक्ते कृति इत्युक्ते कृत् प्रत्ययः इति नार्थः, किन्तु करोति इति कृत्। यथा सूत्रकृत्, भाष्यकृत्, वार्तिककृत् इति वर्तते, यथा तद्रीत्या करोति इति कृत्। डुकरीकरण इत्यस्मात् धातोः क्विप् प्रत्ययः क्रियते, स च सर्वलोपि। अनन्तरं प्रत्ययलक्षणेन पित्वमादाय ह्रस्वान्त धातुम् आदाय ह्रस्वस्य इति कृतसूत्रेण ते तु आगमे कृते कृत् इति। कृत् नाम कः अर्थः, करोति इति कृत् नाम कर्ता इत्यर्थः, न तु कृत्प्रत्ययः इति। इदानीम् एवं रीत्या कर्ता इत्यर्थस्य का आवश्यकता इति चेत्, भेदिका देवदत्तस्य यज्ञदत्तस्य काष्ठानाम् इति लोके प्रयोगः अस्ति। अत्र भेदिका इत्यत्र भिदर्विदारणे इत्यस्मात् धातोः हेतुमण्यन्तात् भेदि न लघुपदगुणे भेदि इति जाते पर्यायारोहणोत्पत्तिषु नुच् इति सूत्र नुच् प्रत्यये कृते नकारचकरणमन्दलोपे युववर्णसूत्रेण अकादेशे भेदि अक। अत्र इकारस्य निचः लोपः क्रियते नेरडिसूत्रेण भेद अक भेदक टाप् प्रत्यये कृते भेदक टाप् भेदक प्रत्ययस्थात् कात् पूर्वस्य ददाप्यसुभेद सूत्रेण दकारोत्तरवर्तिनः अकारस्य स्थाने इकारादेशे कृते भेदिका इति भवति। इदानीं वाक्यं कथमस्ति, भेदिका देवदत्तस्य यज्ञदत्तस्य काष्ठानाम् इति। नाम द्वौ कर्तारौ अत्र स्तः। कथं, प्रयोजकः कर्ता भवति यज्ञदत्तः, प्रयोज्यः कर्ता भवति देवदत्तः। इदानीं कर्तृकर्मणो कृते सूत्रानुसारेण भेदक इति कृदन्तपरत्वमादाय उभयत्रापि कर्त्रोः नाम देवदत्तशब्दादपि कर्तरि षष्ठी, यज्ञदत्तशब्दादपि कर्तरि षष्ठी इष्टा, किन्तु अत्र उभयोः अनयोः कर्त्रोः मध्ये कः प्रधानभूतः कर्ता इत्युक्ते निजन्तेन बोध्यः यः प्रयोजकः कर्ता स एव प्रधानः इति हेतोः प्रधानाप्रधानयोः प्रधाने कार्यसम्प्रति न्यायेन यज्ञदत्तशब्दादेव तत्र षष्ठीविभक्तिः स्यात्, प्रयोज्यता कर्तृवाचकात् तु न स्यात्। कुतः इत्युक्ते प्रधानाप्रधानयोः प्रधाने कार्यसम्प्रति, किन्तु उभयत्रापि इष्टम्। अतः करोति इति कृत् इति व्युत्पत्तिः स्वीक्रियते चेत् तदानीं कृत् नाम कर्तृसामान्यं नाम प्रयोजककर्तुः विषये यथा षष्ठीविभक्तिर्भवति प्रयोज्यकर्तृवाचकात् षष्ठीविभक्तिर्भवति। अतः इत्येतादृशप्रयोजनसिद्ध्यर्थं करोति इति कृत् इति व्युत्पत्तिबोधनाय
अस्मिन् सूत्रे कृद्ग्रहणम् आवश्यकं किल इति पुनः शङ्का। तत्र समाधानम् उच्यते, भोः विना अपि कृद्ग्रहणं कर्तृसामान्यस्य ग्रहणं भवत्येव इति। कथम् इत्युक्ते देवदत्तेन यज्ञदत्तेन पाच्यते तण्डुलः इति प्रयोगः। अत्रापि पूर्ववत् पाच्यते इत्युक्ते डुपचष्पाके इत्यस्मात् धातोः हेतुमण्यन्तात् कर्मणि लटि पाच्यते इति। नाम पचति यज्ञदत्तः, पाचयति देवदत्तः। अत्र जाग्रते पश्यन्तु, इदानीं पाच्यते इत्यत्र तिङा कर्म उक्तं, कर्ता नोक्तः। अतः कर्तृकरणयोस्तृतीया इति सूत्रेण कर्तृतृतीया भक्तिः भवति। कस्मात् भवति? देवदत्तशब्दादपि भवति, प्रयोजवाचकादपि भवति, यज्ञदत्तशब्दादपि भवति, प्रयोज्यवाचकादपि भवति। किन्तु भौदुक्तरीत्या प्रधानाप्रधानयोः प्रधानकारसंज्ञायानुसारेण एकस्मादेव स्यात् प्रयोजवाचकात्, प्रयोज्यवाचकात् तु न स्यात्, किन्तु उभयत्र वर्तते। भवतु अत्र अन्यः प्रयत्नः कोऽपि विहितो वा, नाम प्रयोज्यकर्तरि अपि तृतीया सम्पादनार्थम् इत्युक्ते कोऽपि प्रयत्नः नास्ति। अतः विनापि प्रयत्नं तत्र यथा कर्तरि उभयत्रापि कर्तरि, नाम प्रधाने अप्रधाने च कर्तरि तृतीया भक्तिः सिद्धा, एवम् अत्रापि प्रधाने कर्तरि अप्रधाने च कर्तरि षष्ठी भक्तिः साधयितुं शक्या एव इति हेतोः तदर्थमपि कृद्ग्रहणम् अनावश्यकमेव। अनया रीत्या सर्वैः प्रकारैः विनापि कृद्ग्रहणम् अभीष्टस्यार्थस्य सिद्धत्वात् अस्मिन् सूत्रे कृद्ग्रहणं कथञ्चिदपि अनावश्यकमेव इति पूर्वपक्षिणः आशयः। नाम यद्यपि तिस्रः शङ्काः आगताः, नलोकावीतसूत्रे अनुवृत्त्यर्थं कृद्ग्रहणम् आवश्यकम्, उभयप्राप्तिविदसूत्रे अन्यपदार्थबोधनार्थं कृद्ग्रहणम् आवश्यकं, करोति इति कृति व्युत्पत्त्यर्थं कृद्ग्रहणम् इत्येवं रीत्या याः शङ्काः कृताः तासां सर्वासां शङ्कानां समाधानमुक्तम्। अतः कथञ्चिदपि कृद्ग्रहणम् अनावश्यकमेव इति आक्षेप्तुः आशयः। अनया रीत्या अस्मिन् पाठे कर्तृकर्मणोः कृते इति सूत्रस्य लघुव्याख्यानं कृद्ग्रहणम् अनावश्यकमेव इति आक्षेप्तुः आशयः। नलोकाविनिष्ठाकरणतृणामिति सूत्रे अनुवृत्त्यर्थं कृद्ग्रहणम् अनावश्यकमेव, उभयप्राप्तो कर्म इति सूत्रे उभयप्राप्तविति बहुव्रीः बोधनार्थं कृद्ग्रहणं नावश्यकमेव, करोति इति कृत् इति व्युत्पत्तेः आवश्यकता नास्त्येव। नाम तद्रीत्या व्युत्पत्तेरभावेपि कर्तृसामान्यग्रहणं भवत्येव इति तत्र सोदाहरणमुक्तम्। इत्थं सर्वैरपि प्रकारैः कृद्ग्रहणं विनापि कृद्ग्रहणे स्थिते सति यावत् प्रयोजनं तत्सर्वं सिद्ध्यत्येव इति हेतोः कृद्ग्रहणम् अनावश्यकमेव इति पूर्वपक्षिणः दृढीयान् पूर्वः पक्षः इति एतावता अयं पाठः सम्पन्नः इति शम्।